क्षीर समुद्र राज तनया हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्दे जङ्गामश्वं पुरुषाणाम् अश्वपूर्वां दधमध्यां हस्तिनाद प्रमोदिनी श्रियं देवीमुपह्वजे श्रीर्मा देवीर्जुषताम् पद्मे स्थितां पद्मवन्नां तामिहो पद्मये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरदमहं प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वां वृणे आदित्यवर्णे तपसोधि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तराजश्च भाया अलक्ष्मीः उपैतु मां देवसखकीर्तिश्च मणिना सह
प्रादुर्भूतस्मि रास्ते कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलाङ्गेष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वः निर्णुद मे गृहात् नित्यपुष्टाङ्गरीशिलीश्वरीगं सर्वभूतानां तामिह पक्वये श्रियं मनसकममाकोदिं वादः सत्यमजीमहि पशूनां रूपमन्यस्य मयि श्री गृहे च देवी मातरम् श्रियं वासय मे कुले आर्द्रां व्यकरणी ज्येष्ठिं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मी जातवेद पुष्करणी पुष्टिं सुवर्ण हेममालिनी सूर्यं हिरण्मयीं लक्ष्मीं जातवेद हस्ते पद्मालये पद्मदलाय साक्षी विश्वप्रिये विष्णुमनानुकूले पत्पादपद्मं मयि सन्निधत्स्व श्रिये जातश्रियाणिरीयाय श्रियं वयो जयतृभ्यो अमृतत्ममायं भवन्ति सद्या सामिधामिदद्रौ श्रिय एवैनन्दश्रियामादधाति सन्ततमृचावषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः एवं वेदा ॐ महादेव्यै च विद्महे विष्णुपत्ने च धीमहि ब्रह्मो लक्ष्मी विद्महे विष्णुपत्ने च धीमहि ब्रह्मो लक्ष्मी प्रचोदयात् भूमिर्भुम्नाद्योर्वरिणा तरिक्षं महित्वा उपस्थेते देव्यरिदे निमन्नादमन्ना ध्यायादधे
निरक्रमेण सलन् मातरम् पुनः पितरञ्च प्रयां सुवाहा तदं श्रद्धामविराजति वाक्पतङ्गायसि श्रिये वज्रस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचन यक्षम् महिषः सुवः यत्त्वा क्रुद्धपरो वपमन्युना यदवर्त्या सुकल्पपघ्ने तत्त वपुनस्त्व दीपयामसि यत्ते मन्युपर तस्य पृथिवी मनुदध्वसे सवश्च सभाभवन् वेदिनी देवी वसुन्धरास्यात् वसुधा देवी वासवी ब्रह्मवर्चसं पितृणा स्तोत्रं चक्षुर्मनः सावित्री हनो देवी मत्यगी महोधरणि महाध्यरिच्छा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसरिरिह परिधत्तङ्गाय विष्णुवत्नी महि देवी माधवी माधवप्रिया लक्ष्मी प्रियसखी देवी नमाच्युत वल्लभ धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नाधरा प्रचोदयात् धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नाधरा प्रचोदयात् मन्तरिक्षम् श्रोणीरेश्रव इच्छमाना पुण्यग्श्लोकम् यजमानाय कृण्वति गृणाहि कृतवति सवितराधिपत्यै पयस्वतीरन्तिराशानो अस्तु घोराश्चेजानाहतो यामनोता बृहस्पतिर्मा
मातरे स्वतपाय सन्धुवान माता अभिनो गृणन्तु इष्टम् भो त्रस्यं वरुणः भवद्वर्यमा शन्न इन्द्र बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि ऋतं वदिष्यामि वज्रं वदिष्यामि तन्मामवतु तद्भक्तारमवतु भवतु मा भवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः ब्रह्मावादिशम् कृतमवादिशम् सत्यमवादिशम् मामावीत् तद्वक्तारमावीत् आवीत् वक्तारम् तेजस्विनावधेतमस्तु मावित्विषावहै ॐ शान्ति शान्ति शान्तिः अमवाचे याचोदिताय चानुदिता तस्यै वाच नमो नमो भाचे नमो भाजस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपदेभ्यो मामामृषयो मन्त्रकृतो मन्त्रपदय परादुर्माहर्षि मन्त्रकृतो मन्त्रपति दुष्टा देवेभ्यश्च मेभ्यो जन्म पृथिवी जन्म विश्वमिदं जगतु शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये स्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे
प्रजायै पशूना भूयादुपस्तदनमहं प्रजायै पशूना भूया संप्रणपानौ भृत्या मापाथं प्रणपानौ मामाहारिष्ठ मधुमनिष्ये मधुजनिष्ये मधुवदिष्यामि मधुमति देवेभ्यो वाजमुद्यास शुश्रूषेण्या मनुष्येभ्यस्तं मा देव अवन्तु शोभायै पितरो नु मदन्तु ॐ शान्ति शान्ति शान्तिः पतु सूर्यः आदिशं भवन्तु नश्यकं रात्रि प्रतिदीयत समुषाणो व्युच्छतु समादित्य उदेतु नः शिवानश्यन्तमभव सुवृणीव सरस्वती माते व्योम सन्दृशीयैव स्वशिवास्तु मत्वा मन्दो भूयास्मवास्तोच्छिस्मत्यभास्तस्य भूया प्रतिष्ठावन्त भूयास्म प्रतिष्ठाय स्थित्स्म स भूया योऽस्मान् द्वेष्ट्यं च वयं द्विष्मः विश्वभेदजो देवाना दूत ईयसे विमो वातो वात असिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः सहयन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये शुभः प्रपद्ये भूर्भुवस्तुभः प्रपद्ये वायुम् प्रपद्ये नात्ता देवता प्रपद्ये
अन्तरिक्षम् उर्वन्तरम् बृहदग्नय पर्वतश्चयवाद स्वस्ति मान्तय स्वस्त्या स्वस्ति मानसानि प्राणापानो मृत्यो मापातं प्राणापानो मापाहारेष्टं मयि मेधा मयि प्रजा चित्र आभुवदूति सदा वृध सखा यशतिष्ठया वृता अष्ट्वा सत्यमदन मगिं हिष्ठमत् सदन्धसः दृढादिदारुजेवसु अभिगृणः सखीनामभिता तस्य भाजयते हमः सतीरिव मातरः स्मा अलङ्गमभूयस्य क्षयाय जिम्बथा आपो जनयथा जनः अन्तरिक्षगिं शान्तं दद्वायुना शान्तं तन्मे शान्तगिं शुचगिं शमयतु शान्तिर्दिरश्चान्तिरवान्तरः
शान्तिर्नक्षत्राणि शान्तिरभस्य तिरोगधयस्य तिर्वनस्पतयस्य सत्यं धर्मश्चैतानि मोत्तिष्ठन्त मनो तिष्ठन्तु मामागश्रीश्च क्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिशुः पर्जन्यस्य सुष्मेणोदस्थाममृता गो अनु तच्चक्षुर्देवहितं पुरस्ता शुक्रमुच्चरत् पश्येम शरदः शरं जीवेम शरदः शरं नन्दाम शरदश्चतं भोगाम शरदश्चतं भवाम शरदश्चतगौ शृणवाम शरदश्चतं ब्रब्रवाम शरदश्चतमजीदास्याम शरदश्चतं धारितेयं पृथिवी ब्रह्मणा महि धारितमेन महदन्तरिक्षं दिवन्दाधार पृथिवी गंसदेवाय यदहं वेद तदहं धारयाणि मामद्वेदो दिविश्वसतु मेधामनीषि मामिदगिं समीति भूतस्य भव्य स्यावरुद्धि सर्वमायुरयाणि सर्वमायुरयाणि स्वरः मात्रा
सह नौ येष सह नौ ब्रह्म वर्चसम् सदस्य किं हिताय उपानिषदम् याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधि ज्योतिषमधि विद्यमधि प्रजमध्यात्मे ज्योतिषम् अधाधि विद्ये आचार्य पूर्वरूपम् अन्ते उत्तररूपे विद्यासन्धि प्रवचन किं सन्धाने विद्यधि विद्यम् अधाधि प्रजे माता सन्धाने इत्यधि प्रजम् अधाध्यात्मे अधराहर पूर्वरूपम् उत्तराहरुत्तररूपे सन्धिः वासन्धाने इत्यध्यात्मम् इति मामः सगोहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्येन सुवर्गेण लोकेन यश्चन्दसा मृषभो विश्वरूपः सर्वतस्वा प्रतिवेशसि
प्रमाभाहि प्रमापद्य स्प्रण
ओमिति सामानि गायन्ति ओमोऽमिति शस्त्राणि शगुंसन्ति ओमित्येद्भर्य प्रतिगरं प्रतिगृणाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन् स्वाध्याय प्रवचने च सर्वश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च स्वाध्याय प्रवचने च मानुषञ्ज स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचनाधीतरा तप इति तपो नित्यः पौरुषिष्टिः ध्याय प्रवचने एवेति नाको मोद्गल्यः ष्टङ्गिरेरिव ऊर्ध्वपवित्रभाजिनीव स्वमृतमस्मि द्रविणगुं सवर्चस अमृतो क्षितः इति त्रिशङ्को वेदानुवचन सत्यं वद सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् ऊर्जेन प्रमदितव्यम् स्वाध्याय प्रवचनाय व्यायम् न प्रमदितव्यम् प्रश्वदितव्यम् श्रद्धया देय अश्रद्ध
वृत्त विचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मरुजिनः युक्ता आयुक्ताः अरोक्षा धर्मगामाः स्युः यथा ते तत्र वर्तेरन् बृहस्पतिः नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो नमेव प्रत्यक्षं ब्रह्मासि नमेव प्रत्यक्षं ब्रह्मावारिशम् ऋतमवादिशै सत्यमवारिशम् वैरेन्न माप्नुवन्ति नमः
विभूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते धान्येन वर्धन्ते अद्यते च भूतानि तस्मादन्नन्दनुच्यत इति तस्माद्वारे तस्मादन्नरसमयते अन्योन्तरात्मा प्राणमयः तेनैष पूर्णः समादेश पुरुषविध एव तस्य पुरुषविधता प्राण एव शिरः ज्ञानो दक्षिणपक्षः अपान उत्तरपक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदभ्येष श्लोको भवति ಕಪ್ಪುವೇ
సరి వచ్చినా